ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று வெள்ளிக்கிழமை மாங்கல்ய பலம் தரும் மகத்தான ஸ்லோகம் ஸ்ரீ கல்யாண ஸ்தவம் இது ஸ்ரீ ஆதிசங்கரன் அருளியது ஷோடசி ஸ்ரீ வித்யாவின் மூல மந்திரத்தின் ஒவ்வொரு எழுத்தின் அடிப்படையில் இந்த ஸ்தோத்திரத்தில் பதினாறு ஸ்லோகங்கள் உள்ளன கல்யாண விருஷ்டி ஸ்தோத்திரம் அல்லது ஷோடசி கல்யாண ஸ்தோத்திரம் அல்லது கல்யாண விருஷ்டி ஸ்தவம் என்று இந்த ஸ்தோத்திரம் அழைக்கப்படுகிறது மூன்று முறை கிரீம்கார மந்திரம் உள்ள இந்த அற்புத ஸ்தோத்திரத்தை

कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवतां जनानां एतावदेव जननिस्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते चने निध्यमुद्यतरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुदया प्लुतस्य एषा त्वनाम कलुषाः कतिवा न सन्ति ब्रह्मादयः प्रतिभवम् प्रलयाभिभूता एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत्रिपुरसुन्दरी तावकीनम् कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृणन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमबटाभिभवं विहाय दीव्यन्ति नन्दनवने सखलोकपालैः हन्तुः पुरामदिगलं परिपीयमाणः क्रूरः कथन्न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्दं देवस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्ग्रिसरसीरुहयोः प्रणामः किञ्च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे चमकतीं वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथम् त्वय्येव भक्तिभरितम् त्वयि बद्धतृष्णम् हन्ते तरेष्वपि मनांसि निदाय चान्ये भक्तिम् वहन्ति किल पामरदैव त्वामेव देवि मनसा समनुस्मरामि मेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरी मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रम् जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाक्यां किं नाम दुर्लभमिह त्रिपुरादिवासे माला किरीटमदवारणमाननीया तान् सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत् कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वन्द्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यं कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य कण्डपरशोः परभैरवस्य शाङ्कुशैक्षवशरासनपुष्पबाणा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्दम् तेजः परम् बहुलकुङ्कुमपङ्कशोणम् बास्वत्किरीटममृतां शुकलावतं सं मध्ये परमामृतार्द्रम् ह्रीङ्कारमेव तव नाम तदेव रूपं त्वन्नाम दुर्लभमिह त्रिपुरे गृणन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुखसम्भवादेः ह्रीङ्कारत्रय सम्पुटेन मकता मन्त्रेण सन्दीपितं स्तोत्रम् यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वशगालक्ष्मीचिरस्तायिनी वाणी निर्मलसूक्तिवारभरित जागर्ति दीर्घं वयः इति श्री भगवत श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ कल्याणवृष्टिस्तव सम्पूर्णः श्रीगुरुभ्यो नमः